पंचनमुक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुणम् एषो पंचनमुक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुणम् एषो पंचनमुक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुणम् एषो पंचनमुक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुणम् एषो पंचनमुक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् नमो अरिहन्तानं